ओम मुनित्रयं नमस्कृत्य उक्तिः परिभाव्य च वैयाकरणसिद्धान्तकौमुदीयं विरच्यते। सर्वेभ्यः श्रोतृभ्यः नमः। अस्माभिः गतपाठे यद्यत् पठितं तद् एकवारं स्मरामः। वयं वैयाकरणसिद्धान्तकौमुदी इत्याख्यस्य ग्रन्थस्य तत्र तद्धितेषु शैशिकप्रकरणं पठन्तः स्मः। अस्य प्रकरणस्य अस्माकं क्रमे 11 पाठः गतपाठः प्रवृत्तः। तस्मिन् 11 पाठे तत्र वयं सर्वादौ गहादिगणे पठितं सूत्रं कुग्जनस्य परस्य च इति पठितवन्तः। जनशब्दात् छ प्रत्ययः, परशब्दात् छ प्रत्ययः, जनशब्दस्य परशब्दस्य च कुगागमः भवति इति तस्य अर्थः दृष्टः। जनकीयं परकीयम् इति रूपद्वयं साधितं। ततः परं देवस्य च इत्यपि गणसूत्रान्तरं पठितं। तस्य देवकीयम् इति रूपं साधितं। देवशब्दात् छ प्रत्ययः, देवशब्दस्य च कुगागमः भवति इति तस्य अर्थः पठितः। ततः कौमुद्याम् एकं वचनं पठितं। स्वस्य च, स्व इत्यस्मात् शब्दादपि छ प्रत्ययः, कुगागमश्च स्वशब्दस्य भवति इति स्वकीयम् इति सिद्ध्यति। तदनन्तरम् अग्रे तत्र सूत्रं पठितं। गणसूत्रमेव वेणुकादिभ्यश्छण् वक्तव्यः इति अथवा छण्वाच्यः। तत्र वैणुकीयं, वैत्रकीयम्, औत्तरपदकीयम् इति उदाहरणत्रयं दृष्टम्। एतदुदाहरणत्रयेण एव तत्र उदाहरणत्रयेण एव अस्माभिः निश्चितं यत् अस्मिन् गणे एतावन्तः एव शब्दाः भवन्ति इति। इदं वार्तिकम् इति क्वचित् ग्रन्थेषु दृश्यते। गणसूत्रम् इति तु अत्रैव मूले उक्तम् अस्ति। ततः सूत्रं पठितं प्राचाङ्कटादेः। प्राग्देशवाचिनः कटादेश्छः स्यात् इति तस्य अर्थः। अण इति प्रत्ययस्य अपवादः सः भवति। कटनगरीयं, कटघोषीयं, कटपल्वलीयम् इत्यादीनि उदाहरणानि तत्र साधितानि। ततः राज्ञः कच इति सूत्रं पठितं। राजन् इत्यस्य यः नकारः तस्य ककारादेशः भवति। छ प्रत्ययः तु वृद्धाच्छः इत्यनेन एव तत्र सिद्धः भवति। राजकीयम् इति तत्र उदाहरणं साध्यते। ततः वृद्धादकेकान्तखोपधात् इति सूत्रं पठितम्। अक इक एतदन्तात् खोपधाच्च वृद्धाद्देशवाचिनः छः स्यात् अर्थात् छ प्रत्ययः भवति इति तस्य सूत्रस्य अर्थः दृष्टः। तत्र ब्राह्मणकीयः इति उदाहरणं साधितं। तस्य उदाहरणे अर्थविवरणपुरस्सरं ग्रन्थकारेण उक्तं ब्राह्मणको नाम जनपदः यत्र ब्राह्मणाः आयुधजीविनः तत्र जातः ब्राह्मणकीयः इति। समीचीनं। तदनन्तरं कन्थापलदनगरग्रामह्रदोत्तरपदात् इति सूत्रं पठितं। तत्र कन्थादिपञ्चकोत्तरपदात् देशवाचिनः वृद्धाच्छः प्रत्ययः भवति इति तस्य अर्थः सूत्रस्य दृष्टः। ठञ्ठिठादेः अपवादः अयं भवति इत्यपि तत्र दृष्टं। दाक्षिकन्थीयम् इति उदाहरणं। ततः
दाक्षिपलदीयं, दाक्षिनगरीयं, दाक्षिग्रामीयं, दाक्षिहृदीयम् इति च उदाहरणं, नाम इमानि 5 उदाहरणानि तत्र साधितानि क्रमशः शैषिके अर्थे छप्रत्ययेन। ततः पर्वताच्च इति सूत्रं पठितं। पर्वतशब्दात् शैषिकः छप्रत्ययः भवति। तत्रैव विभाषामनुष्ये इति सूत्रान्तरं पठितं। तत्र मनुष्य भिन्ने अर्थे पर्वताच्छः प्रत्ययः वा स्यात्, अर्थात् विकल्पेन भवति इति तस्य अर्थः दृष्टः। पक्षे अणप्रत्ययोऽपि भवति, अतः पर्वतीयानि, पार्वतानि वा फलानि इति उदाहरणानि तत्र अस्माभिः दृष्टानि। अमनुष्ये तु पर्वतीयो मनुष्यः इत्येव तत्र भवति इति अस्माभिः दृष्टम्। ततः चतुर्थाध्यायस्य द्वितीयस्य पादस्य अन्तिमं सूत्रं पठितं। तच्च कृकणपर्णाद् भारद्वाजे इति पठितं। तत्र भारद्वाजदेशवाचिभ्यां छप्रत्ययः भवति इति तस्य अर्थः अस्माभिः दृष्टः। कृकणीयं पर्णीयम् इति उदाहरणद्वयं साधितं। भारद्वाजदेशवाची तु यन्नास्ति तत्र तु अणैव भवति औत्सर्गिकः, अतः तत्र कार्कणं पार्णम् इति उदाहरणद्वयम् अस्माभिः साधितं। समीचीनम्। एतावान् विषयः अस्माभिः गते पाठे पठितः। इदानीं वयम् अग्रिमस्य पाठस्य आरम्भं कुर्मः। ततः पूर्वं गतपाठस्य अन्ते व्याख्यायाः पङ्क्तिः का पठिता तत् पश्यामः। पर्वताच्च इत्यादि स्पष्टं तावदेवासीत्, नाम सूत्रत्रयं युगपदपि व्याख्यात्रा न व्याख्यातं तत्र अविशेषात्, नाम सरलतया एव अवगन्तुं शक्यत्वात्। समीचीनम्। ततः तत्र अग्रिमं सूत्रम् अस्माभिः अधुना पठनीयं वर्तते। चतुर्थाध्यायस्य प्रथमे तत्र तृतीये पादे प्रथमं सूत्रम् अस्माभिः पठनीयं वर्तते। तच्च सूत्रम् इत्थं। युष्मदस्मदोरन्यतरस्याङ्खञ्च इति। तत्र पदच्छेदः। युष्मदस्मदोः षष्ठ्यन्तं पदं भवति, अन्यतरस्यां सप्तम्यन्तं पदं भवति, खञ् इति प्रथमान्तं पदं भवति, च इति अव्ययपदं भवति। समीचीनम्। अनेकपदम् इदं सूत्रं, नाम कति पदानि सन्ति पश्यन्तु। युष्मदस्मदोः इत्येकं पदम्, अन्यतरस्याम् इति द्वितीयं, खञ् इति तृतीयं, च इति चतुर्थम्। युष्मदस्मदोः इत्यत्र विग्रहः द्रष्टव्यः। युष्मच्च अस्मच्च। युष्मदस्मदौ तयोः युष्मदस्मदोः इति इतरेतरयोगद्वन्द्वः प्रकृते भवति। समीचीनम्। प्रकृते प्रत्ययः परश्च ज्ञाप्रातिपदिकात् तद्धिताः समर्थानां प्रथमाद्वा शेषे एते सर्वेपि अनुवर्तन्ते। किञ्च प्रकृते सूत्रे चकारः पठितः खलु, च इति, तस्मादपि कश्चन प्रत्ययविशेषः अत्र स्वीक्रियते, तद् वक्ष्यते अग्रे। चाच्छः नाम चकारात् छकारोऽपि अत्र लभ्यते इति तद् मूले एव कथयन्नस्ति ग्रन्थकारः। चाच्छः नाम सूत्रे पठितेन चकारेण छकारप्रत्ययः अपि अत्र स्वीक्रियते, पक्षे अणप्रत्ययोऽपि भवति इति। यथा अन्यतरस्याम् इत्यपि अस्ति खलु सूत्रे एव। अन्यतरस्याम् इत्यस्य कः अर्थः? विभाषा, अर्थात् विकल्पेन। समीचीनम्। ततः तत्र
किं कथयति व्याख्याता तत् पश्यामः। कथयति युष्मदस्मच्छब्दयोः इह नाम अनयोः द्वयोः शब्दयोः अत्र शब्दस्वरूपपरत्वात् तयोः स्वकीयं शब्दस्वरूपं गृहीतं वर्तते। त्यदादीनि सर्वैर्नित्यम् इति एकशेषो न भवति। एवं किल त्यदादीनि सर्वैर्नित्यं तत्र एकशेषः उच्यते खलु। त्यदादिषु तत्र एकशेषः भवति, कश्चन एकः अवशिष्यते इति अस्माभिः समासप्रकरणे एकशेषव्यवस्था पठिता वर्तते पूर्वं। तर्हि उभयोः कश्चन शब्दः अत्र यः अस्ति सः एकः कश्चन अत्र शेषः, तस्य एकस्य कस्यचन शेषः अत्र भवेत् त्यदादीनि सर्वैर्नित्यम् इत्यनेन। परन्तु तथा न भवति। कुतः? प्रकृते युष्मदस्मदयोः उभयोः स्वरूपम् अत्र गृहीतं वर्तते। विशेषेण स्वरूपं गृहीतं वर्तते। कथयति पञ्चम्यर्थे षष्ठी इति नाम युष्मदस्मदोः इत्यत्र या षष्ठीविभक्तिः श्रूयते वस्तुतः तत्र पञ्चम्यर्थः वर्तते, पञ्चम्याः सः अर्थः। तत्र अर्थम् अग्रे कथयति युष्मच्छब्दात् अस्मच्छब्दाच्च जाताद्यर्थेषु खञ् स्यात् इत्यर्थः। नाम खञ् इति प्रत्ययो भवति इति तस्य अर्थः। समीचीनं। चाच्छः नाम चकाराच्छ प्रत्ययोऽपि तत्र भवति। समीचीनं। तर्हि युष्मद्शब्दः अथवा अस्मद्शब्दः इति आभ्यां शब्दाभ्यां खञ् तु भवत्येव, छकारोऽपि पक्षे भविष्यति अन्यतरस्याम् इत्युक्तं। तर्हि खञ् अन्यतरस्याम् अर्थात् विकल्पेन भवति। तर्हि पक्षे केन भाव्यम् इति चेत् पक्षे तत्र चकारः यः पठितः तस्मात् चकारः छ प्रत्ययः पूर्वं यः उक्तः गर्तोत्तरपदाच्छ इत्यत्र तस्य अत्र अनुकर्षणं क्रियते, अनुवर्तनं भवति। सम्यक्। अग्रे उच्यते गर्तोत्तरपदादित्यतः इत्यधिकृतः छः नाम ततः यः छ प्रत्ययः अधिकृतः चकारेण समुच्चीयते इत्यर्थः। नाम चकारेण तस्यापि अत्र समुच्चयः नाम तस्यापि अत्र स्वीकारः, तस्यापि अत्र अन्तर्भावः अथवा ग्रहणं क्रियते इत्यर्थः। पक्षे अणिति मूले उक्तं खलु, तस्य अर्थं कथयति अन्यतरस्यां ग्रहणादिति भावः। नाम अन्यतरस्यामिति ग्रहणं कृतं खलु, तद्ग्रहणबलात् पक्षे अण् इत्यपि प्रत्ययो भवति इति। एवं खलु। तत्र कथयति अत्र युष्मदस्मदोः इति योगो विभज्यते। व्याख्याता कथयति यद्यपि मूले अयं विषयः नोक्तः परन्तु भाष्यादिषु कदाचित् उक्तः स्यात् इति कृत्वा अत्र वदन् अस्ति एषः युष्मदस्मदोः इति योगो विभज्यते। समीचीनम्। आभ्यां छो भवति नाम युष्मच्छब्दात् अस्मदशब्दात् छ प्रत्ययः भवति। कथयति खञ्च इति योगान्तरं। खञ्च इति एकम् अन्यत् सूत्रं क्रियते। युष्मदस्मदोन्नत्रस्यां खञ्च इति अस्ति खलु, खञ्च इति अन्यत् सूत्रं क्रियते। एवं खलु। अग्रे कथयति आभ्यां खञ् भवति इत्यर्थः खलु। नाम द्वितीयं सूत्रं यद् कृतं तत्र युष्मदस्मदोः इत्यस्य अनुवर्तनं। तर्हि आभ्यां खञ् भवति इत्यर्थः, खञ्च भवति इत्यर्थः, खञ् अपि भवति इति। कथयति अन्यतरस्यामिति योगान्तरं। नाम अन्यतरस्यामिति तृतीयं सूत्रं क्रियते। तस्य अर्थः क्रियते आभ्यां वा छखञ्, आभ्यां छखञ् वा स्तः इति। नाम छ प्रत्ययः खञ् प्रत्ययश्च विकल्पेन आभ्यां भवति। पक्षे अण् इत्यर्थः, पक्षे अण् प्रत्ययः भवति इति। तर्हि त्रयः प्रत्ययाः न मूले भवन्तः पश्यन्ति चेदपि स्पष्टं भवति। पश्यन्तु युष्मदस्मदोरन्यतरस्यां खञ् प्रत्ययः भवति इति सूत्रे, मूलसूत्रे एव अस्ति।
अत्र चकारः पठितः तस्मात् छ प्रत्ययः अपि आभ्यां भवति, एवं खलु। तर्हि खञ् प्रत्ययः छ प्रत्ययः तु युष्मदस्मदोः खञ्च एतावता सूत्रेण एव भवति। एतत् प्रत्ययद्वयं विकल्पेन भवति। तर्हि अपरस्मिन् पक्षे किं भवति इति चेत् अपरस्मिन् पक्षे तत्र अणप्रत्ययः औत्सर्गिकः भवति। एवञ्च आहत्य त्रयः प्रत्ययाः अत्र फलिताः भवन्ति। सम्यक् एवं किल। अतः इदानीम् अस्माभिः प्रकृते छ प्रत्ययपक्षे अपि रूपाणि, खञ् प्रत्ययपक्षे अपि रूपाणि साधनीयानि, छ प्रत्ययपक्षे अपि साधनीयानि, अण प्रत्ययपक्षे अपि रूपाणि साधनीयानि वर्तन्ते इति अवधार्यम्। सम्यक्। ततः अग्रे कथयति आभ्यां योगान्तरमित्युक्तं खलु। ततः कथयति आभ्यां छखञ् वा स्तः पक्षे अण इत्यर्थः। कथयति अतो न यथासङ्ख्यम् इति भाष्ये स्पष्टम्। अतः यथासङ्ख्यत्वम् अत्र न प्रवर्तते। अर्थात् द्वौ प्रकृते शब्दौ स्तः, युष्मद् शब्दः अस्मद् इति च शब्दः। द्वौ एव प्रत्ययौ भवतः सूत्रानुसारं। कुतः? खञ् इति तु सूत्रे साक्षात् पठितः, चकारेण छकारस्यापि अनुवर्तनं भवति, तर्हि प्रत्ययद्वयं सिद्धं खलु। तर्हि युष्मद् शब्दात् खञ् एव भवतु, अस्मद् शब्दात् च छ प्रत्ययः एव भवतु इति योऽयन्नियमः यथासङ्ख्यनियमः अत्र न प्रवर्तते। सम्यक्। प्रकृते योगविभागः आश्रीयते। युष्मदस्मदोः खञ्च इति एकं सूत्रं, युष्मदस्मदोः इति एकं सूत्रं क्रियते, खञ्च इति द्वितीयं सूत्रं क्रियते, अन्यतरस्याम् इति तृतीयं सूत्रं क्रियते। एवं रीत्या एकस्यैव सूत्रस्य त्रिधा विभागं कृत्वा प्रकृते युष्मदस्मद्भ्याम् अर्थात् युष्मदस्मद् इति आभ्यां शब्दाभ्याम् उभाभ्यां खञ् प्रत्ययोऽपि भवति, छ प्रत्ययोऽपि भवति, अण प्रत्ययोऽपि भवति इति विवेकः। सम्यक्। अतः यथासङ्ख्यनियमस्तु प्रकृते नैव प्रवर्तते इति भाष्ये स्पष्टं। भाष्ये इदं स्पष्टीकरणं कृतं वर्तते। समीचीनम्। ततः कथयति तर्हि सर्वादौ तत्र छ प्रत्ययपक्षीयं रूपम् उपस्थापयति। यतः खञ् यद्यपि सूत्रे आदौ खञ् अस्ति, तदनन्तरं चकारात् छकारस्य अनुवर्तनम् आगच्छति, तदनन्तरम् अन्यतरस्याम् अर्थात् पक्षे अणं भवति। परन्तु खञ् अणि तु विशेषः कश्चन वर्तते, तदर्थम् एकं सूत्रम् इतोपि आरब्धव्यं वर्तते। अतः यत्र महान् विशेषः नास्ति तत्प्रत्ययान्तम् आदौ एव उदाहरणम् उदाहरति, तद्भवति युष्मदीय इति। समीचीनम्। तत्र उच्यते युष्मदीय इति। अग्रे कथयति द्विवचनान्तात् बहुवचनान्तात् च छः इति। उपरि पश्यन्तु, युवयोः युष्माकं वा अयम्, एवं खलु। तस्येदम् इत्यादि शैषिके अर्थे एषा व्यवस्था, अथवा शैषिकः अर्थः कोऽपि युक्तः अर्थः गृहीतुं शक्यः। समीचीनम्। तर्हि किमुच्यते? युवयोः युष्माकं वा इति विग्रहः उच्यते। प्रकृते तव अयम् इति विग्रहः कुतः न कृतः? एतस्य स्पष्टीकरणम् अग्रे एव भविष्यति। युवयोः युष्माकं वा इति युष्मदीयः, आवयोः अस्माकं वा इति अस्मदीयः इति अग्रिमम् उदाहरणं साध्यते इति द्विवचनान्ततया बहुवचनान्ततया एव विग्रहः कुतः कृतः? तव अयम्
अथवा मम अयम् इति विग्रहः युष्मदीयः अस्मदीयः इत्यस्य विषये कुतः न कृतः इत्यत्र अस्ति विशेषः, तदग्रे ज्ञास्यते। तत्र तथा अपि विग्रहः भवति, परन्तु तत्र रूपं भिन्नं भवति। सम्यक्, तद् अग्रे ज्ञास्यते। समीचीनं। तर्हि तत्र उच्यते, नाम व्याख्यातारं पश्यन्तु। युष्मदीय इति द्विवचनान्त बहुवचनान्ताच्च, द्विवचनान्तात् बहुवचनान्ताच्च छः। द्विवचनान्तं यद् वर्तते, बहुवचनान्तं च यद् वर्तते, तस्मात् छ प्रत्ययो भवति इत्यर्थः। समीचीनं। तर्हि युवयोः अयं, युष्माकम् अयम् इति विग्रहे मूलशब्दः कः? तत्र युष्मद् इति। युष्मद् ओस्, युष्मद् आम् इति ओसन्तात् आमन्तात् वा आमन्ताच्च, अर्थात् द्विवचने बहुवचने च युगपत् विग्रहः तत्र अवगन्तव्यः। युष्मद् इति अवशिष्यते सुबोधातुप्रातिपदिकयोः इत्यादिकं सर्वं विधाय युष्मद् छ, छस्य इ आदेशः, तद् व्याख्याता कथयन्नेव अस्ति। छस्य इ आदेशः युष्मद् ईय, युष्मदीय सुप्रत्ययः सस्य ऋत्वे विसर्गे सति युष्मदीयः इति रूपं तत्र भवति सिद्धम्। समीचीनम्। ततः अग्रे कथयति। युष्मदि एवमेव अस्मदीयः इत्यपि अत्रापि विग्रहः एवमेव कर्तव्यः। उपरि नाम एकेन विग्रहेण एव विषयः स्पष्टः स्यात् इति कृत्वा अस्मदीयः इत्यस्य विग्रहः नोक्तः, तस्य विग्रहः अस्माभिः कर्तव्यः। कथम्? आवयोः अस्माकं वा अयम् अस्मदीयः इति भवति। आम्, मम एव इति अस्मदीयः न भवति, अथवा तव एव, अथवा मम अयम् इति अस्मदीयः इति रूपं न भवति। एवं खलु? तव अयम् इति युष्मदीयः इति प्रयोगः न भवति, तत्र भिन्नः प्रयोगः भवति, तदग्रे वक्ष्यते। सम्यक्। युवयोः एव अयं युष्मदीयः, अथवा आवयोः युवयोः अयं युष्मदीयः, आवयोः अयम् अस्मदीयः इति वा तत्र भवति इति। समीचीनं। ततः अग्रे उच्यते सुब्लुकी युवादेशस्य निवृत्तिः इति। तस्य विभक्तौ परे विधानात्, नाम प्रकृते सुब्लुक् भवति, अर्थात् विग्रहः कथं क्रियते एकत्र पश्यन्तु। अपरत्रापि स्पष्टता भवति। युवयोः युष्माकम् इति विग्रहः कृत एव वर्तते किल। अलौकिकविग्रहः कथं क्रियते? युष्मद् ओस्, एवं खलु? युष्मद् आम् इति अलौकिकविग्रहः क्रियते। अस्मात् ओसन्तात् आमन्तात् च तत्र छ प्रत्ययः भवति। तत्र सुबोधातुप्रातिपदिकयोः इत्यनेन सुलुक् क्रियते। सम्यक्। सुब्लुकि कथयति युवादेशस्य निवृत्तिः इति, नाम युवादेशः न भवति। तत्र शब्दाधिकारे अस्माभिः सूत्रं पठितं। युष्मच्छब्दविषये अस्मच्छब्दविषये च या व्यवस्था शब्दाधिकारे अस्माभिः पठिता, तां व्यवस्थां भवन्तः स्मरेयुः इति भावयामि। समीचीनं। तर्हि तत्र कथयति सुब्लुगि युवादेशस्य निवृत्तिः इति। केन युवादेशः भवति? युवावौ द्विवचने, द्विवचने परतः युवादेशः भवति, अत एव युवाम् इति रूपं खलु साधयामः। एवं खलु? अथवा युवयोः इति वा रूपं साधयामः, परन्तु तस्य प्रकृते प्रवृत्तिः न भवति। कुतः? तत्र द्विवचने सति, नाम तत्र विभक्तौ परतः इत्युच्यते। प्रकृते तु विभक्तिः या वर्तते ओस् वा, एवं खलु? तस्याः विभक्तेः लुग् एव भवति। लुग् भवति चेत् परतः विभक्तिः न लभ्यते, अतः युवादेशः न भवति इति। सम्यक्। एवं खलु? अग्रे उच्यते प्रकृत्यर्थे एकत्वे विभक्तेः लुप्तत्वेपि, नाम प्रकृत्यर्थे एकत्वे, नाम यदि
स्थस्य एकत्वमेव विवक्षितं भवति। युष्मत् शब्दात् एकत्वमेव यदि विवक्षितं भवति, प्रकृते तु द्वित्वं बहुत्वं च विवक्षितम् अस्ति खलु, अतः एव विग्रहः उच्यते युवयोः युष्माकम् इति। यदि एकत्वमेव विवक्षितं तदा विभक्तेः लुप्तत्वेपि एवं खलु त्वादेशो वक्ष्यते, तत्र त्वादेशः अग्रे वक्ष्यते। तत्र प्रायः तद् त्वदीयं त्वदीयः इत्यादयः प्रयोगः यत्र वक्ष्यते तत्र त्वादेशः अग्रे त्वादशो इति अस्ति खलु, त्वदादेशः इति भवेत् वस्तुतः। त्वदादेशः त्वत् इति भवति तत्र, अथवा त्वादेशः इति वा, तत्र एकारः स्थापनीयः, त्वा इत्येव आदेशः भवति, तदा त्वदीय इति रूपसाधनवेलायां स्पष्टी भविष्यति। मम लेखनदोषः कश्चन जातः अस्ति, तत्र त्वादेशः इति वर्तते, तत्र तु भिन्ना व्यवस्था अस्ति, सा व्यवस्था अग्रे वक्ष्यते इति कथयन् अस्ति एषः व्याख्याता। भवतु नाम अग्रे रूपम् उच्यते अस्मदीयः इति, मूले अस्ति खलु विग्रहः कृतः अस्ति अस्मदीयः, तत्र कथयति आवयोः अस्माकं वा अयम् इत्यर्थः। सम्यक्, तर्हि अस्मद् शब्दात् छप् प्रत्ययः तदेव, ततः तत्र गुणादिकं नैव ईयादेशे सति अस्मद् ईय अस्मदीय सुप्रत्ययः सस्यरूपे विसर्गे सति अस्मदीयः इति प्रयोगः भवति तत्र सिद्धः। समीचीनं। ततः उच्यते इदं छप् प्रत्ययस्य तु रूपद्वयं दृष्टं, युष्मदीयः अस्मदीयः। इदानीं कथयति अथ खञ् अणि च विशेषणाः, यतः युष्मदस्मदोरन्यतरस्यां खञ्च इत्यनेन सूत्रेण तु त्रयः प्रत्ययाः खलु विधीयन्ते पक्षे विपक्षे च, अतः तत्र खञ् अपि च अणि, खञ् परतः अणि परतः तु कश्चन विशेषः वर्तते, अतः तत्र विशेषार्थं सूत्रमाह किं सूत्रमस्ति, तस्मिन् अणि च युष्माकास्माकौ इति अस्ति सूत्रम्। समीचीनं। तर्हि तत्र सूत्रस्य पदच्छेदः द्रष्टव्यः। तस्मिन् अणि च, तत्र तस्मिन् इति प्रथमं पदं वर्तते, सप्तम्यन्तं तद् भवति। अणि इति सप्तम्यन्तं वर्तते, च इति अव्ययपदं भवति। युष्माकास्माकौ इति प्रथमाविभक्तेः द्विवचनान्तं भवति। सम्यक्। युष्माकास्माकौ इत्यस्य विग्रहः द्रष्टव्यः। युष्माकश्च अस्माकश्च युष्मास्माकौ, तत्र इतरेतरयोगद्वन्द्वः भवति। ततः प्रकृते युष्मदस्मदोरन्यतरस्यां खञ् इत्यतः खञ् इति अनुवर्तते। युष्मदस्मदोः इत्यस्य अनुवर्तनम् अत्र भवति, अतः किं कथयति तत्र व्याख्याता सूत्रार्थकर्ता च तत् पश्यामः। व्याख्यातारमादौ पश्यामः। पूर्वसूत्रे निर्दिष्टः खञ् तच्छब्देन परामृश्यते, नाम तस्मिन् इत्यत्र वर्तते खलु तच्छब्दः सूत्रे, अस्मिन् सूत्रे, कस्मिन् सूत्रे, तस्मिन्नणि च युष्माकास्माकौ। तर्हि तत्र तस्मिन् इत्यत्र यः तच्छब्दः प्रयुक्तः वर्तते तेन तत्र गतसूत्रे पठितः यः छप् प्रत्ययः सः प्रत्ययः विवक्षितः वर्तते इत्यर्थः। समीचीनम्। अतः तदाह नाम सूत्रार्थं कथयति, किं कथयति, खञ् अणि चेति तत्र उच्यते। मूले पश्यन्तु, युष्मदस्मदोः एतौ आदेशौ स्तः, नाम युष्मद् इति शब्दस्य अस्मद् इति शब्दस्य च एतौ आदेशौ, कौ आदेशौ, युष्माकास्माकौ, युष्माक अस्माक यथासङ्ख्यं भवतः। युष्मद् शब्दस्य युष्माक इति आदेशः भवति,
अस्मच्छब्दस्य स्थाने अस्माक इति आदेशः च भवति। इत्येतौ आदेशौ स्तः खञ् च। एवं खलु खञ् प्रत्ययः यदा परतः भवति, अण प्रत्ययः च यदा परतः भवति तदा। सम्यक् कथयति व्याख्यातारं पश्यन्तु। अत्र स्थानिनोः आदेशयोश्च यथासङ्ख्यं। समीचीनं। यः स्थानी वर्तते, कः वर्तते? युष्मच्छब्दः, अस्मच्छब्दश्च। आदेशः कः वर्तते? युष्माक अस्माक। युष्माक इति एकः, अस्माक इति च अपरः। अनयोः एव यथासङ्ख्यत्वं वर्तते इति कथयति। न तु परनिमित्तयोः, नाम परतः यौ प्रत्ययौ उक्तौ अथवा अपेक्षितौ तयोः यथासङ्ख्यत्वं प्रकृते नास्ति। एवं किल। नाम प्रकृते युष्मच्छब्दात् परतः खञ् प्रत्ययः एव अपेक्षितः, तदा तस्य स्थाने युष्माक इति आदेशः भवति इति न। खञ् वा भवतु, खञ् अपि भवितुम् अर्हति परतः, अण अपि भवितुम् अर्हति। नाम तस्मात् परतः खञ् सति अपि अणि सति अपि युष्मच्छब्दस्य यौष्माक इति आदेशः भविष्यत्येव। एवम् अस्मच्छब्दात् खञ् प्रत्ययः अपि भविष्यति, अण प्रत्ययः अपि भविष्यति, परन्तु अस्मच्छब्दस्य स्थाने अस्माक इत्येव आदेशः भविष्यति। सम्यक्। नाम परनिमित्तयोः प्रत्यययोः तत्र यथासङ्ख्यत्वं नास्ति। तत्र कारणं वदति तस्मिन्नणि इति व्यस्तनिर्देशात् इति। नाम तस्मिन् अणि इति पृथक्तया तत्र असमस्तत्वेन पठितं। कुतः? एवमपि खलु पठितुं शक्नोति स्म सूत्रकारः। कथं? तदणि सः चासौ अण च तदण तस्मिन् तदणि तदणि च युष्माकास्माकौ, परन्तु पृथक्तया पठितवान् तस्मिन् अणि च इति। एवं खलु। अतः एवं रीत्या व्यस्तनिर्देशः यः कृतः वर्तते, तेन अनेन व्यस्तनिर्देशेन ज्ञायते यत् प्रकृते परनिमित्तयोः तत्र यथासङ्ख्यत्वनियमः न प्रवर्तते इति व्याख्याता। समीचीनं। तर्हि आहत्य एतावता नाम कथं यथासङ्ख्यनिर्देशः प्रवर्तते इति विषयः यदि पूर्णतया न स्पष्टः, तर्हि अयं तु अत्र विषयः बुद्धौ स्थापनीयः यत् खञ् प्रत्ययः अण प्रत्ययः च युष्मच्छब्दादपि भवति, अस्मच्छब्दादपि भवति, तत्र यथासङ्ख्यत्वनियमः नास्ति। युष्मच्छब्दात् परतः खञ् प्रत्ययो वा भवतु, अण प्रत्ययो वा भवतु, तस्य स्थाने युष्माकादेशः भवत्येव। एवं खलु। अस्माकशब्दात् परतः खञ् प्रत्ययो वा भवतु, अण प्रत्ययो वा भवतु, तस्य स्थाने अस्माक इति आदेशः भविष्यत्येव। यदि तस्य नाम युष्मत् शब्दस्य स्थाने अस्माकादेशः भविष्यत्येव, यदि परतः खञ् वा भवतु, अण वा भवतु इति अभिप्रायः। भवतु नाम उदाहरणे प्रविशति। प्रथमम् उदाहरणं खञ् प्रत्ययपक्षे यौष्माकीणः इति। कथं विग्रहः? युवयोः युष्माकं वा अयम् इति विग्रहः। सम्यक्। उभयथापि विग्रहे युष्मद् इति अवशिष्यते सुब्लुकः परम्। अतः युष्मद् खञ्, तस्य आयनीयः फठगजगां प्रत्ययादिनाम् इत्यनेन ईनादेशः, तदेव अग्रे कथयति ईनादेशः। किम् अवशिष्यते? युष्मद् ईन। सम्यक्। ततः युष्माकादेशः, नाम एतेन सूत्रेण युष्मद् इत्यस्य स्थाने युष्माक इति आदेशः। का स्थितिः? युष्माक ईन। कथयति आदिवृद्धिः केन? तद्धितेष्वचामादेः। कुतः? यतः खञ् परतः ङित् अस्ति। अणत्वम्। एवं खलु।
अतः आदिवृद्धौ तत्र यौष्माक ईन अलोपः यौष्माक ईन यौषमाकीन णत्वं केन अटकुपाङ्गं व्यवायेऽपि इत्यनेन णत्वं भवति यौष्माकीर्ण सुप्रत्ययः सस्यरुत्वे विसर्गे सति यौष्माकीणः इति रूपं सिद्ध्यति एवं खलु ततः आस्माकीनः इति अस्ति द्वितीयः प्रयोगः तत्र उच्यते आवयोः अस्माकं वा अयम् इति विग्रहः सम्यक् तत्र सुब्लुकि सति अस्मद् इत्येव अवशिष्यते अस्मद् खञ् ईनादेशः अस्मद् ईन अस्मद् इत्यस्य स्थाने अस्माक इति आदेशः अस्माक ईन आदिवृद्धिः आस्माक ईन भत्वात् अलोपः आस्माक ईन आस्माकीन सुप्रत्ययः सस्यरुत्वे सर्गे सति आस्माकीनः नाम स्वादिकार्यात् पूर्वम् अणत्वमपि कर्तव्यं केन अटकुपाङ्गं व्यवायेऽपि नैव अत्र तु णत्वस्य प्रसङ्गः एव नास्ति तत्र निमित्तमेव किमपि नास्ति तर्हि कुतः णत्वम् अतः नकारः तथैव तिष्ठति आस्माकीनः इति प्रयोगः सिद्ध्यति सम्यक् इति तु खयः पक्षे रूपद्वयम् इदानीम् अणि उदाहरति कथयति व्याख्याता अणि उदाहरति तत्र प्रथमं रूपं यौष्माकः द्वितीयम् आस्माकः विग्रहः तथैव कथं यौष्माकः इत्यत्र विग्रहः कथं युवयोः युष्माकं वा अयम् इति युष्मद् इति शब्दात् अणप्रत्ययः युष्मद् अण युष्मद् इत्यस्य यौष्माकादेशः युष्माक अण आदिवृद्धिः यौष्माक अलोपः यौष्माक यौष्माक सुप्रत्ययः सस्यरुत्वे विसर्गे सति यौष्माकः इति रूपं तत्र भवति सिद्धं सम्यक् ततः आस्माकः अस्मच्छब्दात् तत्र अणि सति अस्मत् शब्दस्य स्थाने अस्माक इति आदेशः आदिवृद्धिः आस्माक अण आस्माक अलोपः आस्माक आस्माक सुप्रत्ययः सस्यरुत्वे विसर्गे सति आस्माकः इति रूपं भवति तत्र सिद्धं सम्यक् ततः अग्रे उच्यते नाम अणि खञ् च रूपाणि सिद्धानि परन्तु एतावता अस्माभिः तत्र प्रकृतिः या स्वीकृता सा द्विवचनान्ता बहुवचनान्ता वा स्वीकृता युष्मत्शब्दस्य अस्मत्शब्दस्य च अतः एव युवयोः युष्माकं वा अथवा आवयोः अस्माकं वा इति विग्रहः कृतः एकवचनान्ततया विग्रहः न कृतः कुतः यतः एकवचनान्ततया प्रकृतेः ग्रहणे अस्ति तत्र विशिष्टा काचित् व्यवस्था सा च व्यवस्था अधुना अग्रे अस्माभिः पठ्यते तदर्थं तत्र सूत्रम् उपादीयते किमस्ति तवकममकावेकवचने सम्यक् साक्षात् तृतीयं सूत्रम् अस्य पादस्य सूत्रद्वयं तु पूर्वं पठितमेव सम्यक् तवकममकावेकवचने इति सूत्रं किं कथयति इति ज्ञेयं परन्तु ततः पूर्वम् अस्य पदपरिचयः एवं खलु तर्हि तत्र तवकममकौ इति प्रथमाविभक्तेः द्विवचनान्तं पदं भवति एकवचने इति सप्तम्यन्तं पदं भवति तत्र उच्यते तवकश्च ममकश्च तवकममकौ तयोः तवकममकौ तवक नैव तौ तवकममकौ इतरेतरयोगद्वन्द्वः प्रकृते भवति
समीचीनं। तत्र किं कथयति व्याख्याता, तथापि पूर्वं किं किम् अनुवर्तते तद् द्रष्टव्यम्। व्याख्यातारम् अनुसरामः। एकवचने इति युष्मदस्मदोः प्रकृत्योः विशेषणम् इति। एवं किल, युष्मदस्मदोरन्यतरस्यां खञ् चेत् तस्मात् युष्मदस्मदोः इत्यपि अनुवर्तनीयं प्रकृते भवतु नाम। ततः कथयति व्याख्याता, एकवचने इति युष्मदस्मदोः प्रकृत्योः विशेषणम्। एवं खलु, एकस्य वचनम् एकवचनं व्याख्याता कथयति, एकस्य वचनं नाम तस्यापि विग्रहं कुर्वन्नस्ति एकवचने इत्यस्यापि। एकस्य वचनं, वचनम् अर्थात् उक्तिः, एकवचनम् इति भवति। ततः कथ्यते, एकस्य उक्तौ व्याप्रियमाणयोः इति लभ्यते। एकस्य उक्तौ व्याप्रियमाणयोः युष्मदस्मदोः इत्यर्थः लभ्यते इत्यर्थः। व्यापृतिः नाम तत्र प्रवृत्तयोः इत्यर्थः। व्यापृतिः नाम अवस्थितिः अथवा प्रयोगः। नाम एकस्य उक्तौ नाम एकस्य एव उक्त्यर्थं द्वयोः यदा प्रयोगः कर्तव्यः भवति तादृशयोः तयोः इति अर्थः प्रकृते लभ्यते एकवचने इत्यनेन। समीचीनं। तदाह नाम ततः सूत्रार्थः उच्यते। कथम्? एकार्थवाचिनोः इति मूले पश्यन्तु। एकार्थवाचिनोः युष्मदस्मदोः तवकममकौ स्तः खञ् अणिच। एवं खलु, छप्रत्यये परतः एषा व्यवस्था नास्ति, खञ् प्रत्यये परतः अणप्रत्यये परतः च एव एषा विशिष्टा व्यवस्था वर्तते। सम्यक्। पुनः पश्यन्तु सूत्रार्थं चेत् तत्र अवधानं कुर्वन्तु। एकार्थवाची यदा अयं युष्मत् शब्दः अस्मत् शब्दः च भवति, अर्थात् एकवचनान्ततया यदा विग्रहः कृतः भवति इत्यर्थः। समीचीनम्। ततः तादृशयोः युष्मदस्मदोः तवकममकौ नाम युष्मत् शब्दस्य स्थाने तवक् इति आदेशः, अस्मद् इति शब्दस्य स्थाने च ममक् इति आदेशः भवति कदा? यदा खञ् प्रत्ययः अणप्रत्ययः च परतः भवति तदा। प्रकृते अपि खञ् अपि च अणि इति प्रत्ययद्वयं यद् निमित्तभूतं परतः परिगणितं वर्तते तत्र यथासङ्ख्यनियमः न प्रवर्तते। समीचीनं। व्याख्यानात् भवतु। अस्तु। न छप्रत्ययः अपि अत्र भवति, परन्तु तत्र भिन्ना काचित् व्यवस्था। एकवचने छप्रत्ययोपि वर्तते, परन्तु तत्र भिन्ना काचित् व्यवस्था, सा अग्रे वक्ष्यते। रूपाणि साधयामः। तत्र तावत् अणप्रत्ययपक्षे रूपाणि नैव, खप्रत्ययपक्षे रूपं दीयते तावकीनः इति। कथं विग्रहः? तव अयम् इति तत्र विग्रहः कर्तव्यः। युष्मद् सुब्लुकि सति युष्मद् इत्यस्मात् तदेव तत्र क्षन्तव्यः, खप् प्रत्ययः भवति, खञ् इति प्रत्ययः भवति। एवं खलु, युष्मदस्मदोरन्यतरस्यां खञ् च इत्यनेन। एवं खलु। ततः युष्मद् खञ्, युष्मद् ख, अस्य स्थाने युष्मद् इत्यस्य स्थाने तवक इति आदेशः। तवक ख, खञ् अतः आदिवृद्धिः, तावक ख, तस्य ईनादेशः, तावक् ईन, तावकीन, सुप्रत्ययः सस्य रुत्वविसर्गे सति तावकीनः इति प्रयोगः भवति तत्र सिद्धः। एवं खलु। ततः तावकः इति। तर्हि तत्रापि तवक इत्यस्मात् शब्दात् खञ् इति
नैव अण, अयं तु अणप्रत्ययः पक्षे अणप्रत्ययः भवति, एवं खलु। केन? युष्मदस्मदोरन्यतरस्यां खञ्च इत्यनेन पक्षेण इति उक्तं खलु। अतः तद् युष्मद् अण, तवकादेशः तवक अण, आदिवृद्धिः तावक अण, अलोपः तावक् तावक, सुप्रत्ययः सस्य ऋत्विसर्गे सति तावकः इति रूपं सिद्धं भवति। ततः मामकीनः मामकः इति। तत्र मम अयम् इति विग्रहः शैषिकः। अस्मद् शब्दात् खञ् प्रत्ययः अस्मद् इत्यस्य स्थाने ममक इति आदेशः केन? तवक ममकावेकवचने ममक खञ् आदिवृद्धिः मामक ख ईनादेशः मामक ईन मामक ईन मामकीन, सुप्रत्ययः सस्य ऋत्विसर्गे सति मामकीनः इति भवति प्रयोगः सिद्धः। पक्षे मामकः इति नाम अणप्रत्यये पक्षे इदं रूपम्। अतः युष्मद् क्षन्तव्यः अस्मद् अण आदि तत्र ममकादेशः ममक अण आदिवृद्धि मामक मामक अर्थात् अलोपः मामक, सुप्रत्ययः सस्य ऋत्विसर्गे सति मामकः इति प्रयोगः भवति सिद्धः। सम्यक्। इदानीम् एकार्थवृत्तिवाचिनः अपि युष्मत् शब्दात् अस्मत् शब्दात् वा न छप्रत्ययोऽपि भवति खलु, परन्तु छप्रत्यये पक्षे अस्ति काचिद् विशिष्टा व्यवस्था, तत्र कथयति। आम्, ततः पूर्वं विग्रहः अत्र कर्तव्यः एव खलु। मम तव अयम् अथवा मम अयम् इत्यादि विग्रहेषु तत्र युष्मत् शब्दात् छप्रत्ययः अस्मत् शब्दात् च छप्रत्ययः। समीचीनम्। छेत्विति मूले उक्तं छेतु नाम छप्रत्यये परतः तु विशिष्टा काचिद् व्यवस्था वर्तते इति। सा का व्यवस्था इति चेत् तद् सा उच्यमाना वर्तते। किं? तत्र प्रत्ययः वर्तते, सूत्रं वर्तते, ततः पूर्वं व्याख्यातः कथयति छेत्विति एकार्थवृत्तयोर्विशेषो वक्ष्यते इत्यर्थः इति शेषः। नाम छेतु इत्यत्र इदं योजयित्वा वाक्यपूर्तिः कर्तव्या। किं नाम एकार्थवृत्तयोः युष्मदस्मदोः विशेषः वक्ष्यते, नाम विशेषः अधुना अत्र वक्ष्यते अचिरेण एव इति शेषः, नाम इति शेषपूर्णेन छेतु इति कौमुद्याः वाक्यस्य अर्थः पूर्णतया अवगन्तव्यः इत्यर्थः। समीचीनं भवतु। सूत्रम् एवं भवति प्रत्ययोत्तरपदयोश्च इति। तत्र प्रत्ययोत्तरपदयोः इति एकं पदं भवति। सप्तमी विभक्तेः द्विवचनान्तं पदं तद् भवति। अग्रिमं च इति पदं भवति, तच्च अव्ययपदं भवति। समीचीनं। ततः व्याख्यातः कथयति पश्यन्तु साप्तमिकमिदं नाम इदं सूत्रं साप्तमिकं वर्तते। सप्तमे भवं साप्तमिकम् अथवा सप्तमस्य इदं साप्तमिकं। समीचीनं। नाम सप्तमाध्याये इदं सूत्रं वर्तते। सप्तमाध्यायस्य द्वितीयपादस्य 98तमं सूत्रम् इदं भवति। समीचीनं। प्रकृतसूत्रं प्रति तत्र प्रत्ययोत्तरपदयोः इति पदच्छेदः दृष्टः खलु। सप्तमी विभक्ते द्विवचनं च इति अव्ययपदं भवतु। नाम प्रकृतसूत्रं प्रति त्वमावेकवचने इत्यस्मात् सूत्रात् त्वमौ इत्यनुवर्तते। तदेव व्याख्यातः कथयन्नस्ति त्वमावेकवचने इत्यनुवर्तते। अग्रे कथयति युष्मदस्मदोरनादेशे इत्यतः युष्मदस्मदोः इत्यनुवर्तते। सम्यक्। ततः
मपर्यन्तस्येत्यधिकृतं तस्य अधिकारः वर्तते। एतत् अयं सर्वो विषयः अस्माभिः तत्र शब्दाधिकारे पठितः आसीत्। भवन्तः स्मरेयुः युष्मदस्मच्छब्दनिरूपणवेलायां। तदाह नाम अतः नाम सर्वम् अनुवृत्त्यादिकं मनसि कृत्य सूत्रार्थं कथयति किम् मपर्यन्तयोरित्यादि मूले पश्यन्तु। मपर्यन्तयोः एकार्थयोः त्वमौ स्तः। एवं खलु प्रत्यये उत्तरपदे च एवं खलु व्याख्यातपूर्वमुक्तमासीत् खलु प्रकृत्यर्थैकत्वे विभक्तेः लुप्तत्वेऽपि त्वादेशो नैव नैव इदन्न सत्यं तत्रैव नाम त्वादेशः तु अन्यत्र भवति इति। एवं खलु भवतु नाम तर्हि किं नाम अस्य सूत्रस्य अर्थः कः प्रत्ययोत्तरपदयोश्च पश्यन्तु मपर्यन्तयोः एकार्थयोः त्वमौ स्तः नाम एकार्थवाचिनोः अस्मद् युष्मद् इत्यनयोः शब्दयोः मपर्यन्तयोः त्वमौ इति आदेशौ स्तः। नाम युष्मद् इत्यत्र मपर्यन्तः यः भागः अस्ति अस्य शब्दस्य तस्य स्थाने त्व इति आदेशः सम्यक्। अस्मद् इत्यस्य मपर्यन्तः यः भागः वर्तते तस्य स्थाने तत्र अस्म इति आदेशः भवति। एवं किल त्वमौ स्तः इति खलु उच्यते। नाम युष्म एतावान् भागः अस्ति मपर्यन्तः युष्मद् इत्यस्मिन् शब्दे तस्य स्थाने कः आदेशः त्व इति आदेशः। अस्मद् इत्यत्र मपर्यन्तः भागः वर्तते अस्म तस्य अस्म इत्यस्य स्थाने कः आदेशः त्व इति म इति आदेशः सम्यक् इति सूत्रस्य अर्थः। परन्तु कदा प्रत्यये उत्तरपदे च नाम प्रत्ययः यदा परतः भवति तदा अथवा परतः किमपि उत्तरपदं भवति तदा वा इदं सम्भवति। समीचीनम्। तदाह सूत्रार्थः उक्तः। इदम् उदाहरणे प्रविशामः। त्वदीयः मदीयः इति सम्यक् कथं सिद्ध्यति तत्र तदेव विग्रहः अस्माभिः कृतः एव खलु युष्मद् नाम तव अयं मम अयम् इति विग्रहानन्तरं युष्मद् छ अस्मद् छ इति खलु वर्तते। तर्हि छ प्रत्यये परतः तदेव प्रत्ययोत्तरपदयोश्च प्रत्ययपरकत्वं वर्तते। अतः प्रत्ययोत्तरपदयोश्च इत्यनेन सूत्रेण युष्मद् इत्यत्र मपर्यन्तः यः भागः वर्तते कः युष्म इति तस्य स्थाने कः आदेशः त्व इति आदेशः किम् अवशिष्यते त्व अद् अतो गुणे पररूपं त्वद् छ स्थाने इ आदेशः त्वद् ईय त्वदीय सुप्रत्ययः सस्य ऋत्वविसर्गे सति त्वदीयः इति रूपं सिद्धं भवति। समीचीनम्। एवमेव मदीयः इति अस्मद् छ प्रत्ययपरतः प्रत्ययोत्तरपदयोश्च इत्यनेन सूत्रेण मपर्यन्तस्य नाम अस्म इत्यस्य स्थाने म इति आदेशः किम् अवशिष्यते म अद् छ म अद् इत्यत्र पररूपं मद् छ स्थाने इ आदेशः मद् ईय मदीय सुप्रत्ययः सस्य ऋत्वविसर्गे सति मदीयः इति रूपं भवति तत्र सिद्धम्। समीचीनम्। अग्रे कथयति सुब्लुकि तव ममयोः निवृत्तौ नाम सुब्लुकि सति तव ममयोः निवृत्तौ मपर्यन्तयोः त्वदिति मदिति च आदेशौ इति। नाम सुब्लुकि सति तव आदेशः मम इति च आदेशः न भवति। तव ममौ ङसि
इति खलु उच्यते। तेन तवादेशः अथवा ममादेशः न भवति। कुतः? विभक्तिः एव परतः नास्ति, तदर्थं तु विभक्तिः परतः अपेक्षिता भवति। परन्तु मपर्यन्तयोः त्वदिति मदिति च आदेशो, वस्तुतः त्व अपि च म इत्येव आदेशः भवति। अद् तु तस्य पश्चात् अवशिष्टः भवति इति। समीचीनम्। अतः त्वदीयः मदीयः इति एतद्रूपद्वयं सिद्ध्यति। नाम सः त्वादेशानन्तरं यः अद् अवशिष्यते तदपि मेलयित्वा कथयन्नस्ति। कः? व्याख्याता। वस्तुतः त्वद् इति आदेशस्तु न कृतः, न च मद् इति आदेशः कृतः। आदेशः कः कृतः? त्व अपि च म। युष्मद् इत्यस्य मपर्यन्तस्य त्व इति आदेशः, अस्मद् इत्यत्र मपर्यन्तस्य म इति आदेशः। ततः अद् अद् इति उभयत्र अवशिष्यते, ततः अतो गुणे इत्यनेन युष्मद् अस्मद् इति सिद्धम् इति भावः। समीचीनम्। ततः अग्रे उच्यते विभक्तिपरकत्वाभावान् शेषे लोपः। नाम शेषे लोपः, अद् इत्यस्य लोपः भवति, अवशिष्टः यः भवति तस्य लोपः भवति। परन्तु शेषे लोपः इत्यस्यापि प्रकृतिप्रवृत्तिः नास्ति। कुतः? यतः विभक्तिपरकत्वं तदर्थमपेक्षितं, तच्च अत्र नास्ति। प्रकृते तु छप् प्रत्ययः अथवा उत्तरपदत्वप्रसङ्गः अस्ति, विभक्तेः तु लुक् भवति इति चापि अस्माभिः शब्दाधिकारप्रकरणे सर्वं पठितं वर्तते। सम्यक्। नाम तानि तानि सूत्राणि इत्यर्थः। शेषे लोपः अपि च तव मम विधायकञ्च सूत्रम् इत्यर्थः। समीचीनम्। ततः कथयति उत्तरपदे परे उत्तरपदे तु परे त्वत्पुत्रो मत्पुत्र इत्युदाहरणम्। सम्यक् दत्तमेव खलु, मूले उदाहरणं मूलेपि प्रदत्तमेव वर्तते। किं? त्वत्पुत्रः मत्पुत्रः इति खलु उदाहरणं। तर्हि तत्र कथं विग्रहः? तव पुत्रः इति विग्रहः, षष्ठीसमासः वा न वा? मम पुत्रः इत्यत्रापि षष्ठीसमासः वक्तव्यः वा न वा? तर्हि तत्र तदेव युष्मद् ङस् पुत्रसु अस्मद् ङस् पुत्रसु इति उभयत्रापि विग्रहः भवति वा न वा? उभयत्रापि विग्रहे सति षष्ठी इत्यनेन समासः, ततः प्रातिपदिकसंज्ञा, ततः सुबुलुकु। सम्यक्। उभयत्रापि किं किम् अवशिष्यते? युष्मद् पुत्र अस्मद् पुत्र इति अवशिष्यते, एवं किल? तत्र एतेन केन? प्रत्ययोत्तरपदयोश्च युष्मद् अस्मद् इत्यनयोः मपर्यन्तयोः क्रमशः त्व अपि च म इति आदेशौ। तर्हि त्व अपुत्रः, अतो गुणे पररूपं त्वद् पुत्रः, एवमेव म अद् पुत्रः मद् पुत्रः। मया पूर्वं त्व अ इति उक्तं खलु, तन्न त्व अद् पुत्रः, यथा मपर्यन्तस्य एव खलु आदेशः। तर्हि त्वद् पुत्रः मद् पुत्रः इति लभ्यते। ततः खरिपरझलाञ्चरः स्युतेन दकारस्य चर्त्वेन तकारः त्वत्पुत्र मत्पुत्र इति लभ्यते। ततः सुप्रत्ययः उभयत्रापि सुप्रत्यये सस्यरूपविसर्गे सति त्वत्पुत्रः मत्पुत्रः इति रूपं सिद्ध्यति। वस्तुतः इदमुदाहरणद्वयं समाससम्बद्धं, परन्तु प्रकृते प्रसङ्गानुरोधेन तत्र साप्तमिकं यत् सूत्रं प्रकृते पठितं वर्तते तस्य उपस्थित्या तयोः अपि प्रकृते चिन्तनम् अभूत्। सम्यक्। अतः त्वत्पुत्रः मत्पुत्रः, त्वद्गौः मद्गौः, त्वद्गृहं मद्गृहम् इत्यादीनि रूपाणि तत्र निर्मातव्यानि, व्यवहर्तव्यानि च। समीचीनं। तर्हि मित्राणि, एतावान् विशेषः भवति एतत् सूत्रत्रये। किं किं सूत्रत्रयं? युष्मदस्मदोरन्यदर्स्याङ्खञ् च तस्मिन्नणि च युष्माकास्माकौ तव कममकावेकवचने। सम्यक्। अपि च साप्तमिकमपि अत्र प्रसङ्गवशात् स्वीकृतं सूत्रं प्रत्ययोत्तरपदयोश्च इति।
अद्यतनपाठम् अत्रैव उपसंहरामः। मुनित्रयं नमस्कृत्य तदुक्तिः परिभाव्य च वैयाकरणसिद्धान्तकौमुदीयं विरच्यते। एवञ्च तत्र शैशिकेषु तद्धितप्रकरणस्यास्य 12 पाठः एषः सम्पन्नतां गतः। नमः सर्वेभ्यः श्रोतृभ्यः।